अहमित्येव विभावये भवानी। ध्याये पद्मासनस्थां विकसितवदनां पद्मपत्रायताक्षी हेमाभां पीतवस्त्रां करकलितलसद्देव पद्मां वराङ्गी सर्वालङ्कारयुक्तां सततमभयदां भक्तनम्रां भवानी श्रीविद्यां शान्तमूर्तिं सकलसुरन्तां सर्वसम्पत्प्रधात्री। श्रीमाता श्रीमहाराज्ञी श्रीमत्सिंहासनेश्वरी चिदग्निकुण्डसम्भूता देवकार्यसमुद्यता उद्यद्भानुसहस्राभा चतुर्बाहुसमन्विता रागस्वरूपपाषाढ्या क्रोधाकाराङ्कुशोज्ज्वला मनोरूपेक्षुकोदण्डा पञ्चतन्मात्रसायका निजागुणप्रभापूरमज्जद्ब्रह्माण्डमण्डला चम्पकाशोकपुन्नागसौगन्धिकलसत्कचा कुरुविन्दमणिश्रेणी कनत्कोटीरमण्डिता अष्टमी चन्द्रविभ्राजगणिकस्थलशोभिता मुखचन्द्रकलङ्काभमृगनाभिविशेषका वदनस्मरमाङ्गल्यगुहतोरणचिन्दिका वक्त्रलक्ष्मीपरिवाहचलन्नीनाभलोचना नवचम्पकपुष्पाभनासा दण्डविराजिता ताराकान्तितिरस्कारिनासाभरणभूषिता कदम्बमञ्जरीक्लुप्तकर्णपूर्णमनोहरा ताटङ्कयुगलीभूततपनोडुपमण्डला पद्मरागशिलादर्शपरिभाविकपोलभूः नवविद्रुमबिम्बश्रीन्यत्कारिरदनत्सदा शुद्धविद्याङ्कुराकारद्विजपङ्क्तिद्वयोज्ज्वला कर्पूरवीटिकामोदसमाकर्षद्दिगन्तरा निजसल्लापमाधुर्यविनिर्भत्सितकच्छपी मन्दस्मितप्रभापूरमज्जत्कामेशमानसा अनाकलितसादृश्य चुबुकश्रीविराजिता कामेशबद्धमाङ्गल्यसूत्रशोभितकन्धरा कनकाङ्गदकेयूरकमनीयभुजान्विता रत्नग्रैवेयचिन्ताकलोलमुक्ताफलान्विता कामेश्वरप्रेमरत्नमणिप्रतिपणस्तनी नाभ्यालवालरोमाणि लताफलकुचद्वयी लक्षरोमलताधारता समुन्नेयमध्यमा स्तनभारगणन्मध्यपट्टबन्धवळित्रया अरुणारुणकौसुम्भवस्त्रभास्पत्कटीतटी रत्नकिङ्किणिकारम्यरसनादामभूषिता कामेशज्ञातसौभाग्यमार्दवोरुद्वयान्विता माणिक्यमकुटाकारजानुद्वयविराजिता इन्द्रगोपपरिक्षिप्तस्मरतूणाभजङ्गिका गूढगुल्फाकूर्मपृष्ठजयिष्णुप्रपदान्विता नगधीतिथि सञ्चन्न नमज्जनतमो गुणा पदद्वयप्रभाजालपराकृतसरोरुहा शिञ्जानमणिमञ्जीरमण्डितश्रीपदाम्बुजा मराळी मन्दगमना महालावण्यसेवलिः सर्वारुणानवद्याङ्गी सर्वाभरणभूषिता शिवकामेश्वराङ्कस्था शिवा स्वाधीनवल्लभा सुमेरुशृङ्गमध्यस्था श्रीमन्नगरनायिका चिन्तामणिगृहन्तस्था पञ्चब्रह्मासनस्थिता महापद्माटवी संस्था कदम्बवनवासिनी सुधासागरमध्यस्था कामाक्षी कामदायिनी देवर्षिगणसङ्घातस्फूयमानात्मवैभवा भण्डासुरवधोद्युक्तशक्तिसेना समन्विता सम्पत्करी समारूढसिन्धुरव्रजसेविता अश्वारूढाधिष्ठिता स्वकोटिकोटिविरावृता चक्रराजरथारूढ सर्वायुधपरिष्कृता गेयचक्ररथारूढमन्त्रिणी परिसेविता गिरिचक्ररथारूढदण्डनाथ पुरस्कृता ज्वालामालिनिकाक्षिप्तभक्तिप्राकारमध्यगा भण्डसैन्यवधोद्युक्तशक्तिविक्रमहर्षिता नित्या पराक्रमाटोपनिरीक्षणसमुत्सका। भण्डपुत्रवधोद्युक्तबाला विक्रमनन्दिता। मन्त्रिण्यम्बा विरचितद्विषङ्गवधदोषिता। विशुक्रप्राणहरणा वाराही वीर्यनन्दिता। कामेश्वरमुखालोककल्पितश्रीगणेश्वरा। महागणेशनिर्भिन्नविघ्नयन्त्रप्रहर्षिता। भण्डासुरेन्द्रनिर्मुक्तशस्त्रपत्रस्य वर्षिणी। कराङ्गुलिनखोत्पन्ननारायणदशाकृतिः। महापाशुपतास्त्राग्निर्दग्धासुरसैनिका। कामेश्वरास्त्रनिर्दग्धसभण्डासुरशून्यका। ब्रह्मोपेन्द्रमहेन्द्रादिदेवसंस्तुतवैभवा। हरनेत्राग्निसन्दग्धकामसञ्जीवनौषधिः। श्रीमद्वाग्भवकूटैकस्वरूपमुखपङ्कजा। कण्ठाधकटिपर्यन्तमद्धकूटस्वरूपिणी। शक्तिकूटैकतापन्नकट्यधोभागधारिणी। मूलमन्त्रात्मिका मूलकूटत्रयकळेबरा। कुलामृतैकरसिका कुलसङ्केतपालिनी। कुलाङ्गना कुलान्तस्था कौलिनी कुलयोगिनी। अकुला समयान्तस्था समयाचारतत्परा। मूलाधारैकनिलया ब्रह्मग्रन्थिनिभेदिनी। मणिपूरान्तरुदिता विष्णुग्रन्थिनिभेदिनी। आज्ञाचक्रान्तराळस्था रुद्रग्रन्थिनिभेदिनी। सहस्राराम्बुजारूढा सुधासाराभिवर्षिणी। तटिल।